ब्रह्मेति अधीर्भगवो ब्रह्मेति। श्रीगुरुभ्यो नमः। फलमत उपपत्तेः इति इदानीम् अन्तिमम् अधिकरणम् अस्मिन् पादे। एतावत्पर्यन्तं तत्त्वं पदार्थशोधनार्थं लक्ष्यार्थः प्रदर्शितः, तत्पदस्य लक्ष्यार्थः प्रदर्शितः, शुद्धं स्वरूपं प्रदर्शितम्। इदानीं वाच्यार्थः प्रदर्शनीयः इति सोऽपि प्रदर्शनीयः। नाम श्रुत्यैव अवगन्तुं शक्यः यः वाच्यार्थः सः श्रुत्या एव प्रदर्शनीयः। तदर्थं श्रुतितात्पर्यम् आदाय निर्णयकर्तव्यः इति इदं फलाधिकरणम् इदम् आरभ्यते। वाच्यार्थः कः भवति इत्युक्ते जगन्नियामकः ईश्वरः, तत्पदवाच्यार्थः। तदुपयोगी कश्चित् विचारः क्रियते इत्येव। इदानीं तदपि अवगन्तव्यं। लक्ष्यार्थशोधनं वाच्यार्थशोधनम् इति तदुपयोगी कश्चित् अंशः उपस्थाप्यते चेत् तदर्थम् इति मन्तव्यं, तावदेव। एतेषाम् अधिकरणानां तत्पदार्थशोधनार्थम् इतः परं तत्पदार्थं शोधयिष्यामि एवं रूपेण नास्ति। तत्पदार्थलक्ष्यार्थनिर्णय उपयोगी कश्चन विषयः उक्तः इत्येव मन्तव्यम्। अन्यथा जीवस्यापि त्वंपदार्थशोधनोपयोगी कश्चन अंशः उक्तः। सुषुप्त्यावस्था निरूपिता, स्वप्नावस्था निरूपिता, स्वप्नावस्थानिरूपणद्वारा स्वप्रकाशत्वं समर्थ्यते। एवं रीत्या कश्चित् सम्बन्धः अस्ति चेत् पर्याप्तम्। सूत्रभाष्ये सङ्गतिः नाम तावदेव। तदपेक्षया तत्र आग्रहं कृत्वा प्रयोजनं नास्ति। इदानीं वाच्यार्थनिरूपणं क्रियते। अभ्यर्हितत्वात् लक्ष्यार्थस्तु सूचितः। इदानीं वाच्यार्थः सूच्यते। वाच्यार्थनिर्णयोपयोगी कश्चित् अंशः उच्यते इति तात्पर्यं। कः अंशः इति चेत् फलदातृत्वं, कर्मफलनियामकत्वम्। ईश्वरस्य प्रपञ्चनियमनं नाम किं? कर्मफलनियमनमेव प्रपञ्चनियमनम्, अन्यत् किमपि नास्ति। एवं खलु? प्रपञ्चनियामकः ईश्वरः इत्युच्यते, स एव वाच्यार्थः। किं नाम तस्य प्रपञ्चनियमनम् इत्युक्ते प्राणिनां कर्मानुसारेण फलदातृत्वम्। इदमेव प्रपञ्चनियमनं नाम, अन्यत् किमपि नास्ति। अतः तन्निरूप्यते। एवं वाच्यार्थनिर्णयोपयोगी अयं विचारः भवति, तावदेव। वाच्यार्थनिर्णयोपयोगी इत्युक्ते वाच्यार्थस्य किं कीदृशं कर्म इति बोधयति, किं स्वरूपम् इति। अयमेव वाच्यार्थः। वाच्यार्थस्तु जगन्नियामकः खलु। तस्य कथं जगन्नियामकत्वम् इति वक्तव्यं। जगन्नियामकत्वं तस्य कथं जगन्नियामकत्वं उच्यते खलु, तावदेव। अत एव मया उक्तं तत्र अत्यन्तम् आग्रहो न कर्तव्यः सूत्रभाष्ये सङ्गतिविषये। अधिकरणानां स्थितस्य गतिः इति रीत्या एव बहुत्र उच्यते इत्येव भाति। तावदेव शक्यते। सूत्रकारस्तु अनेकान् विचारान् निवेशयति तत्र एका सङ्गतिः उच्यते। यतः अन्यत्र इदम् अधिकरणं किमर्थम् अत्रैव अन्यत्र भवतु इत्युक्तेपि तत्रापि किञ्चित् आपत्तिः दातुं शक्यते। यत्र कुत्रचित् स्थापनीयं, क्वचित् स्थाप्यते सूत्रकारेण। यत्र तदधिकरणं स्थापितं तत्र काचन सङ्गतिरस्ति चेत् पर्याप्तं। तदपेक्षया तत्र अभिनिवेशः कर्तुं न शक्यते। एवञ्च एवमेव वदन्ति। फलमत उपपत्तेः तस्यैव ब्रह्मणः व्यावहारिक्याम् ईशित्रीशितव्यविभागावस्थायाम् अन्यस्वभावः वर्ण्यते। अयम् अन्यस्वभावः वर्ण्यते। तस्यैव ब्रह्मणः, तस्यैव एतावत्पर्यन्तं पूर्वाधिकरणे निष्प्रपञ्चं ब्रह्म, निष्प्रपञ्चं पारमार्थिकं यत् स्वरूपं वर्णितं ब्रह्मणः, तस्यैव ब्रह्मणः व्यावहारिक्याम् ईशित्रीशितव्यविभागावस्थायां, व्यावहारिक्याम् अवस्थायाम् अयमन्यस्वभावो वर्ण्यते। यतः इदानीं कर्मफलनियामकत्वम् इत्ययं स्वभावः व्यावहारिक्यामेव अवस्थायां निरूपयितुं शक्यते, न तु पारमार्थिक्याम् इति तथा विशेषणं दत्तं। यदेतदिष्टानिष्टव्यामिश्रलक्षणं कर्मफलं संसारगोचरं त्रिविधं प्रसिद्धं जन्तूनां
किमेतत् कर्मणः भवति आहोस्विद् ईश्वरात् इति भवति विचारणा। कर्मणः सकाशात् भवति वा अथवा ईश्वरस्य सकाशात् भवति वा? तत्र तावत् प्रतिपाद्यते फलम् अतः ईश्वरात् भवितुमर्हति कुतः उपपत्तेः। अत्र एकं क्षणम् अस्मिन् अधिकरणे मीमांसकमतं पूर्वपक्षीकृत्य सिद्धान्तः क्रियते इति वक्तव्यम्। मीमांसकमतं पूर्वपक्षीकृत्य क्रियते। मीमांसकमतं पूर्वपक्षीकृत्य इत्युक्ते कोऽर्थः? ईश्वर व्यापारं विनैव मीमांसकाः कर्मफलं निरूपयन्ति किल, अदृष्टमात्रेण मध्ये अदृष्टं भवति तद्द्वारा कर्मफलं भवति इति। मध्ये ईश्वरस्य नियामकत्वं नाङ्गीक्रियते इति मीमांसकानां कश्चन पक्षः। नैयायिकैः साधारणकारणत्वं स्वीक्रियते, एतैरपि साधारणकारणं नोक्तम्। ईश्वर अनङ्गीकारपक्षमादाय एव उच्यते। इदानीम् ईश्वरस्य अङ्गीकारे एव नास्ति इति जैमिनेर्मतम् इति। तर्हि ईश्वरम् अनङ्गीकृत्यापि कर्मफलव्यवस्था निरूपयितुं शक्यते अदृष्टद्वारा इति यद् मीमांसकमतं तत्काले प्रसिद्धं तदादाय पूर्वपक्षः कर्तव्यः अस्मिन् अधिकरणे इति स्थितिः। तथा सति तदनुसारेण संशयप्रदर्शनीयः खलु। किमेतत् कर्मणो भवति आहोस्विद् ईश्वरात् इति युज्यते वा? कर्मणः सकाशात् फलं भवति वा अथवा ईश्वरस्य सकाशात् भवति वा इत्युक्ते ईश्वरस्य सकाशात् भवति इति सिद्धान्तिना वक्तव्यमिति मन्यताम्। ईश्वरोऽपि कर्मनिरपेक्षः फलं ददाति इति सिद्धान्तिना वक्तुं शक्यते वा? वैषम्यनिर्घृण्यादि अधिकरणविरोधो भवति, तत्तु अवश्यं न वक्तुं शक्यते। तर्हि कर्मसापेक्षात् ईश्वरात् भवति इत्येव वक्तव्यम्। एवं स्थिते संशयप्रदर्शनं युज्यते वा इति प्रष्टुं शक्यते। कर्मणः सकाशात् भवति वा आहोस्विद् ईश्वरात् भवति वा? पश्यामः। एवं कर्मणः सकाशात् भवति आहोस्विद् ईश्वरात् इति विचारणा युज्यते वा इति आलोचनीयं प्रथमतः। इति संशयः युज्यते वा इति। संशये कर्मणः सकाशात् वा ईश्वरात् वा इति पृष्टे ईश्वरस्तु कर्मनिरपेक्षः इति प्रतीयते खलु। तस्मात् तथा विवक्षा नास्ति तदेव इति विवक्षा कर्तव्या। कर्मसापेक्षात् ईश्वरात् भवति वा अथवा केवलस्य कर्मणः सकाशात् भवति वा इति संशयस्य आकारः विवक्षितः, अन्यथा दोषो भवति। तत्र तावत् प्रतिपाद्यते फलम् अतः ईश्वरात् भवितुमर्हति। सिद्धान्तेन आरम्भः, सिद्धान्तेन उपक्रमः। सिद्धान्तेन उपक्रमः इति कुतः उच्यते? अग्रे पूर्वपक्षसूत्रम् आयाति। उत्सूत्रमिति नास्ति, उत्सूत्रमिति न, पूर्वपक्षसूत्रं पृथक् अस्ति। धर्मं जैमिनिरत एव। धर्मं जैमिनिः कर्मफलसाधनं धर्मं मन्यते जैमिनिः इति जैमिनेः पक्षः अग्रे वक्ष्यते। कुतः उपपत्तेः स हि सर्वाध्यक्षः सृष्टिस्थितिसंहारान् विचित्रान् विदधत् देशकालविशेषाभिज्ञत्वात् कर्मिणां कर्मानुरूपं फलं सम्पादयति इत्युपपद्यते। इदानीं स्पष्टीकृतं। कर्मिणां कर्मानुरूपं फलम् ईश्वरः सम्पादयति, ईश्वरः नियमयति, यथा योग्यं प्रयच्छति। देशकालविशेषाभिज्ञत्वात् इदानीं श्रुतिरेव नोक्ता, उपपत्तिरुक्ता। फलमत उपपत्तेः इत्येव। ईश्वरादेव कर्मफलं श्रुतेः इति नोक्तम्, उपपत्तेः इत्युक्तं। यतोहि उपपत्तिः का? ईश्वरः इत्ययं श्रुतौ श्रुत एव, तत्र सन्देहो नास्ति। सः कर्मफलदातृत्वेन न श्रुतः इति मन्यताम्, तदानीमपि उपपत्त्या कल्पयितुं शक्यते इति। ईश्वरस्तु कर्मफलं ददाति इति विशिष्य किञ्चित् वाक्यं नास्ति चेदपि सा एष ह्येव साधुकर्म कारयति इति वाक्यं, वामनीः भामनीः इत्यादि वाक्यम् उदाहर्तुं शक्यते वस्तुगत्या। अस्य वामानि कर्मफलानि नयति प्रापयति इत्यर्थः। एवं रीत्या वाक्यानि सन्ति, बहूनि सन्ति। तत्सर्वम् अनालोच्यापि उपपत्तिमात्रेणापि सिद्धान्तः कर्तुं शक्यते इति। ईश्वरः कश्चित् अस्ति
इति निर्णीयते चेदपि ईश्वरसद्भावे श्रुतिरस्ति चेत् पर्याप्तं। यतोहि ईश्वरस्य किं नाम ईश्वरत्वम् इति यदा निरूप्यते तदा कर्मफलदातृत्वम् अनादाय तस्य ईश्वरत्वमेव निरूपयितुं न शक्यते। तस्मात् अवश्यं कर्मफलदानरूपः कश्चन व्यापारः तस्य अवश्यं वक्तव्यः इति आयाति। अतः उपपत्तिमात्रेणापि ईश्वरः कर्मफलदाता इति निरूपयितुं शक्यते इति उच्यते। फलमतः उपपत्तेः फलं कर्मफलम् अतः ईश्वरस्य सकाशादेव स हि सर्वाध्यक्षः सृष्टिस्थितिसंहारान् विदधत् विचित्रान् विदधत्। एवं खलु ईश्वरः सिद्ध्यति। सृष्टिस्थितिसंहारकर्तृत्वेनैव सिद्ध्यन् ईश्वरः तथैव सिद्ध्यति। तर्हि देशकालविशेषाभिज्ञत्वात् कस्य कर्मणः कस्मिन् देशे कस्मिन् काले फलं केन भोक्तव्यम् इति तस्य ज्ञाता कश्चन अपेक्षते। सः ज्ञाता अयमेव भवितुमर्हति नान्यः इत्येवं कर्मिणां कर्मानुरूपं फलं सम्पादयति इत्युपपत्तेः। अन्यथा किमर्थं सः जगत् सृजति इत्येतत् निरूपयितुं न शक्यते। स्वस्य फलाय इति न सम्भवति नित्यतृप्तत्वात्। अन्यार्थमिति वक्तव्यम्। अन्यार्थं तस्य कर्मफलम् अजानन् तदर्थं किञ्चित् करोति इति वक्तुं न शक्यते। तर्हि तस्य कर्मफलं जानन्नेव करोति इति वक्तव्यं। जानन् करोति इत्युक्ते इदमेव कर्मफलदातृत्वम्, अन्यत् किमपि नास्ति इति। एवञ्च ईश्वरस्य सद्भावप्रतिपादकं वाक्यमेव श्रुतार्थापत्या तत्र कर्मफलदातृत्वेन रूपेणैव तं प्रापयति इति वक्तुं शक्यते। एवञ्च कर्मफलदातृत्वांशे उपपत्तिरेव पर्याप्ता इति। उपपत्तिः श्रुतार्थापत्तिः। ईश्वरः वाक्यान्तरेण बोधनीयः। विशिष्य फलप्रापकत्वे वाक्यं नापेक्षते, तथापि उपपत्त्या सिद्ध्यति। उपपत्त्या सिद्ध्यति। ईश्वरस्तु सिद्धः अपेक्षते वा? तदपेक्षते। तदर्थं श्रुतिरस्ति। तस्य वाक्य सहस्रं वाक्यानि सन्ति ईश्वरसद्भावप्रतिपादकानि। तेषां सर्वेषाम् अर्थवादत्वकल्पने किमपि बीजं नास्ति। तस्मात् ईश्वरसद्भावप्रतिपादकश्रुतिरेव उपपत्तिविधया कर्मफलदातृत्वेन रूपेण ईश्वरं प्रतिपादयन्ति इति। एतं किमर्थम् एवम् उच्यते इत्युक्ते ये अदृष्टं कल्पयन्ति तेपि उपपत्त्या खलु कल्पयन्ति। सा एव उपपत्तिः अस्माकमपि पर्याप्ता इति। स्वर्गकामो यजेता इत्यादि श्रुतिरेव कार्यकारणभावं घटयन्ती मध्ये अपूर्वं द्वारीकरोति इति। किमियम् उपपत्तिरेव किल। अपूर्वविषये श्रुतिर्नास्ति इत्युच्यते चेत् श्रुतिं विनैव अहं कल्पयिष्यामि इति किल वदति। यागस्य स्वर्गसाधनत्वम् अपूर्वं विना अनुपपन्नं, मध्ये व्यापारं विना अनुपपन्नम् इति श्रुतार्थापत्या अपूर्वं लभ्यते इति। अहमपि वदामि श्रुतार्थापत्या एव ईश्वरस्य कर्मफलदातृत्वं लभ्यते इति अहमपि वदामि इति रीत्या सिद्धान्तिनाम् उपक्रमः। कर्मणस्तु अनुक्षणविनाशिनः कालान्तरभावी फलं भवतीत्यनुपपन्नम्। अभावात् भावानुत्पत्तेः। अतः तदन्यथानुपपत्त्या किञ्चित् कर्म सिद्ध्यति। एवं सृष्टृत्वप्रतिपादके श्रुत्यन्यथानुपपत्त्या फलदातृत्वमपि सिद्ध्यति। किं पठितं? कर्मणस्तु अनुक्षणविनाशिनः अनुक्षणविनाशिनः इत्येव अस्ति वा? एवम्। अन्वक्षविनाशिनः इत्यपि पाठः अस्ति। अन्वक्षं प्रत्यक्षं। यस्य विनाशः प्रत्यक्षसिद्धः प्रत्यक्षसिद्धविनाशवतः इत्यर्थः। कालान्तरफलं एवं कर्मणस्तु अन्वक्षविनाशिनः कालान्तरभावी फलं भवति इत्यनुपपन्नम्। अभावात् भावोत्पत्तेः भावानुत्पत्तेः स्यादेतत्। कर्म विनश्यत् स्वकालमेव स्वानुरूपं फलं जनयित्वा विनश्यति, तत्फलं कालान्तरितं कर्त्रा भोक्ष्यते इति। एवं कल्पयामः इति मध्ये एका शङ्का किं भवति? अपूर्वकल्पनं न इदं न अपूर्वकल्पनं। कर्मैव विनश्यत् स्वकालमेव, नाम विनाशाद् अव्यवहितपूर्वक्षणे एव स्वानुरूपं फलं जनयित्वा विनश्यति। कर्म फलं जनयित्वैव विनश्यति
इति स्वीक्रियताम्। मम यत्किञ्चित् तद् अव्यवहित उत्तरक्षणे जायते तदस्य फलम् इति। तथा न यत् भोक्तव्यं फलं तदेव। इदानीं स्वर्गरूपं फलं भोक्तव्यं चेत् स्वर्गरूपं फलं जनयित्वैव कर्म विनश्यति इति स्वीक्रियते। बाधितं प्रत्यक्षतः बाधितं खलु इत्युक्ते न बाधितं तत् फलं कालान्तरितं कर्त्रा भोक्ष्यते इति तस्य भोगस्तु कालान्तर्भावी। फलं तु तत्र उत्पन्नं फलमुत्पन्नं तर्हि अहम् इदानीमपि दुःखी अस्मि कुतः एतत् इत्युक्ते सत्यं तव भोगः न आरब्धः इति। स्वर्गस्तु तव उत्पन्न एव कुतस्तर्हि अहं दुःखी इति न प्रष्टव्यं। फलभोगस्तु प्रत्यक्षसिद्धो नास्ति तव फलभोगस्तु न आरब्धः। तदपि बाधितं यतोहि शरीरादिकमपि अस्यैव यागादेः फलमिति वक्तव्यं। तदुत्पन्नं चेत् अत्र स्थितिः भोगायतनं न उत्पन्नं तदपि यस्य कर्मणः फलं सुखसाधनम् उत्पन्नम् इति न सुखम् उत्पन्नम् इत्येव। सुखम् उत्पन्नम् सुखसाधनम् उत्पन्नम् इति अभिप्रायो न। अस्याः कोटेः इदं केन अभिप्रायेण उच्यते इत्युक्ते फलम् उत्पन्नं भोगस्तु न जातः। भोगस्तु शरीरान्तरे भविष्यति। भोगोपयोगि शरीरान्तरं प्राप्य अनन्तरमेव भविष्यति इति कल्प्यताम्। शरीरोत्पत्ति कथं कालान्तरे कथमिति केन फलशब्देन किमुच्यते? फलशब्देन सुखमेव। सुखम् उत्पन्नम् इत्युक्तौ सुखं तु ज्ञातैकसत्ताकं खलु। तत्सर्वम् इदानीं न प्रष्टव्यम् एवं स्वीकर्तव्यमिति। सूक्ष्मरूपेण तिष्ठति इति ज्ञातैकसत्ताकत्वं मास्तु तर्कः खलु तदपि आक्षिप्यतां। ज्ञातैकसत्ताकत्वं मास्तु सुखम् इति किञ्चित् उत्पन्नं तस्य तत् तिष्ठति एतावता अनुभवगोचरतां न प्राप्तः। ज्ञातैकसत्ताकत्वम् अन्येषां सुखानां लोके प्रसिद्धम् इदं तु विलक्षणं कालान्तरभावी भोक्तव्यं फलम्। एवं लोके व्यवहारः वर्तते तस्य तु फलं तु जातं मया भोगस्तु न आरब्धः इति वर्तते। तस्य कः अभिप्रायः? फलसाधनं सिद्धं वर्तते सामग्र्यः सिद्धाः सन्ति किन्तु ताभिः सामग्रीभिः सम्बन्धः अनुत्पन्नः इत्येव खलु। सामान्यतः तथा न। इदानीं सुखव्यतिरिक्तं फलं चेत् फलमिति व्यवहारोऽपि भवति। इदानीं तण्डुलपाकः क्रियते तण्डुलपाकस्य किं फलम्? ओदननिष्पत्तिः फलम् इति। ओदनं तु सिद्धम् ओदनस्तु सिद्धः भोजनं तु न आरब्धम् इति भवति। तावन्मात्रेण कल्पनमिदं युक्तमिति न। एवं कल्पनम् एका कल्पना क्रियते तादृशलौकिकन्यायम् आदाय क्रियते। तण्डुलपाकस्य किं फलम् इत्युक्ते ओदननिष्पत्तिः सा जाता वा? जाता। त्वया भुक्तं वा? न भुक्तम्। इतः परं भोक्ष्यते इत्युच्यते किल। कालस्तु न जातः भोजनस्य पश्चात् भुज्यते इति वदस्तु इति एका कल्पना। इदम् अयुक्तम् इति उच्यते। गौरवमस्ति अत्रापि न अपूर्वकल्पनं न क्रियते इति। ईश्वरोऽपि न कल्प्यते अपूर्वमपि न कल्प्यते। इदं सुखम् उत्पन्नं चेत् क्वचित् सूक्ष्मरूपेण तिष्ठति इति वक्तव्यं। तत् कुत्र इति कल्पनीयं? तस्मिन्नेव तिष्ठति। तस्मिन् नाम पुरुषे। तर्हि सूक्ष्मरूपेण तर्हि उत्पन्नमिति व्यवहारः कथम्? अस्तु एतद्विषये बहु न वक्तुं शक्यते तावदेव एका दुर्बलकोटिरेव। एवं किञ्चित् उक्तं तावदेव। कर्म विनश्यत् स्वकालमेव स्वानुरूपं फलं जनयित्वा विनश्यति तत्फलं कालान्तरितं कर्त्रा तदेव फलं कालान्तरितं कर्त्रा भोक्ष्यते इति। अयमेकः तर्कः। तदपि न परिशुध्यति। प्राग् भोक्तृसम्बन्धात् फलत्वानुपपत्तेः। फलत्वव्यवहार एव न घटते इत्युच्यते। भोक्तृसम्बन्धं विना भोक्तृसम्बन्धात् प्राक् फलत्वव्यवहारो न भवति। भवति चेत् सः गौणः। इदानीं पूर्वोक्तरीत्या तज्जन्यत्वमात्रेण फलत्वव्यवहारः कदाचित् भवति। भोक्तृसम्बन्धो भविष्यति इत्यभिप्रेत्य ओदनादौ मया लौकिकम् उदाहरणम् उक्तं किल। ओदनादौ पाकजन्यत्वं वर्तते। जन्यमात्रं नाम फलम् इति कश्चित् व्यवहारः भोक्तृसम्बन्धो भविष्यति इत्यभिप्रेत्य तदपि कुतः इत्युक्ते प्रत्यक्षसिद्धं। मम तु तत् पुरतः प्रत्यक्षसिद्धमिति कृत्वा अग्रे अहम् अवश्यं भोक्ष्याम्येव इति मम निर्णयोऽप्यस्ति। तद्वशात् प्रत्यक्षसिद्धेषु कदाचित् तथा फलत्वव्यवहारः भोक्तृसम्बन्धात् प्रागपि नाम भोजनारम्भात् प्रागपि मम इदं भविष्यति भोगोपयोगी भविष्यति इत्यभिप्रेत्य क्लुप्तेषु फलेषु प्रत्यक्षादिसिद्धेषु फलेषु तथा
गौणव्यवहारः कश्चित् सम्भवति सोऽपि मुख्यव्यवहारो न तथापि इदं तु प्रत्यक्षसिद्धं किमपि न जातमत्र कर्म विनष्टमेव फलम् उत्पन्नमिति भवता उच्यते किमपि अस्माकं पुरतः न प्रतीयते तस्यां दशायां गौणोऽपि सः व्यवहारः तत्र न घटते इत्येव अभिप्रायः अतः भोक्तृसम्बन्धात् प्राक् फलत्वव्यवहारो नोपपद्यते तस्मात् फलमुत्पन्नं पश्चादेव भोक्ष्यते इति तु कल्पनं न युज्यते अपि च यदि कल्प्यते तर्हि बहुविधम् इतोपि गुरुभूता कल्पना अनेका आश्रयणीया भवति भवता पृष्टं खलु इदानीं सुखस्य ज्ञातैकसत्ताकत्वं लोकसिद्धं परित्यक्तव्यम् इत्यादि वस्तुगत्या ज्ञातैकसत्ताकत्वं वेदान्तिन एव वदन्ति अन्ये न वदन्ति सुखस्य ज्ञातैकसत्ताकत्वं वदन्ति वा नैयायिकाः कथं वदन्ति प्रक्रिया उचितं न्यायशास्त्रे सुखमुत्पद्यते उत्पद्यते समवायसम्बन्धेन आत्मनि उत्पद्यते इतः परं तदानीम् अनुभूयते तदानीं कथम् अनुभूयते सन्निकर्षापेक्षते सत्यम् उत्पत्तिक्षणे सन्निकर्षो भवति संयुक्तसमवायः मनस्संयुक्तसमवायः तत्पश्चादेव सुखज्ञानम् अत्र तु किं जातं वेदान्तमते साक्षी वर्तते इति कृत्वा उत्पत्तिसमकालं तस्य प्रकाशकः वर्तते तस्मात् सम्भवति सन्निकर्षमपेक्ष्यापि न मनसः इन्द्रियत्वं तत्र प्रत्यक्षत्वोपयोगी इन्द्रियत्वं त्यक्तमस्ति तथा वक्तव्यं खलु इदानीम् इन्द्रियत्वम् अङ्गीकृतं अतः प्रत्यक्ष उपयोगी सन्निकर्ष आद्य आश्रयम् इन्द्रियत्वं नापेक्ष्यते मनसः यत्कालं हि यत्सुखं दुःखं वा आत्मना भुज्यते तस्यैव लोके फलत्वं प्रसिद्धम् न ह्यात्मसम्बन्धस्य आत्मना सुखस्य दुःखस्य वा फलत्वं प्रतीयन्ति लौकिकाः अपि आत्मसम्बन्धं विना असम्बद्धस्य आत्मना असम्बद्धस्य सुखस्य दुःखस्य वा योजनं कर्तव्यम् असम्बद्धस्य आत्मना इति न अन्वयः आत्मना असम्बद्धस्य सुखस्य दुःखस्य वा फलत्वं प्रतीयन्ति लौकिकाः मया सम्बन्धस्तु न प्रतीयते चेत् मम फलम् इति कोऽपि अङ्गीकरोति वा न अङ्गीकरोति तस्मात् ज्ञातैकसत्ताकत्वविषये त्यज्यताम् अन्ततो गत्वा नैयायिकादीनां मते ज्ञातैकसत्ताकत्वं नास्ति परन्तु इदमस्ति ज्ञातैकसत्ताकत्वं यद्यपि ते न स्वीकुर्वन्ति इदं स्वीकुर्वन्ति द्वितीयक्षणे अवश्यज्ञानविषयत्वं सुखम् उत्पन्नं चेत् अज्ञातं नश्यति इति नास्ति ज्ञानविषयस्तु अवश्यं भवति अन्ये बाह्याः पदार्थास्तु उत्पन्नाः भवन्ति परन्तु न ज्ञातं मया इति भवति अवश्यज्ञानगोचरत्वं तदङ्गीक्रियते ज्ञातैकसत्ताकत्वं नाम तथा न तस्य ज्ञानं प्रकाशं विना सत्ता एव न भवति सत्तासम्बन्धे सत्य अवश्यं प्रकाशते इति तु नास्ति सत्तासम्बन्धस्तु प्रथमक्षणे वर्तते नैयायिकमतेपि सत्तासम्बन्धः सत्तानाम तेषां रीत्या सत्ताजातिसम्बन्धः सत्ताजातिसम्बन्धस्तु प्रथमक्षणे अस्ति भोगस्तु न प्रकाशस्तु नास्ति नाम प्रतीतिर्नास्ति वेदान्तमते नियतं प्रतीतिविषयत्वं सत्तासम्बन्धो यदा यदा तदा तदा प्रतीतिविषयत्वमिति इदमेव ज्ञातैकसत्ताकत्वं सत्तासम्बन्धव्यापकज्ञानविषयत्वं सत्तासम्बन्धव्यापकज्ञानविषयत्वम् इदमेव ज्ञातैकसत्ताकत्वं नाम इदं नाङ्गीक्रियते यद्यपि परन्तु नियमेन ज्ञानगोचरत्वं तदङ्गीक्रियते द्वितीयक्षणे अवश्यं ज्ञायते किल तस्मात् तन्मतमपि उल्लङ्घनीयं भवति इदानीं फलम् उत्पन्नं परन्तु उत्पत्त्यनन्तरं द्वितीयक्षणे ज्ञायते वा न ज्ञायते तदा च तत्सर्वम् उल्लङ्घ्य कल्पनं कर्तव्यं तस्मात् इदं मतम् अयुक्तम् अथोच्येत मा भूत् कर्मानन्तरं फलोत्पादः कर्मकार्याद् अपूर्वात् फलमुत्पत्स्यते इति इदानीं प्रसिद्धपक्षः मा भूत् कर्मानन्तरं फलोत्पादः कर्मकार्याद् अपूर्वात् फलमुत्पत्स्यते इति अपूर्वमेव फलस्य जनकम् इति कल्प्यताम् स्वातन्त्र्येण इति न नाम ईश्वरनिरपेक्षतया आम् ईश्वरनिरपेक्षतया इति ईश्वरनिरपेक्षतया भवतु इति तदपि नोपपद्यते
अपूर्वस्य अचेतनस्य काष्ठलोष्टसमस्य चेतनेन अप्रवर्तितस्य प्रवृत्त्यनुपपत्तेः चेतनेन अप्रवर्तितस्य प्रवृत्त्यनुपपत्तेः चेतनेन अप्रवर्तितस्य अचेतनस्य प्रवृत्तिर्न भवति इति प्रसिद्धं। प्रवृत्तिर्नाम स्वव्यापारः न तेन निर्वोढुं शक्यते। यत्किञ्चित् निर्वहणसम्भवेपि व्यवस्थया निर्वोढुं न शक्यते इत्यत्रैव तात्पर्यं। यतः अपूर्वम् इति किञ्चित् चैतन्यवत् पदार्थो न, यतः अपूर्वं न जानाति कुत्र कदा फलम् उत्पादनीयमिति। यदा तावत् अव्यवहित उत्तरक्षणे एव फलं जनयति तर्हि अचेतनमेव भवतु नाम, यतः स्वभाववत् तस्य अयं स्वभावः। अग्निः उत्पन्नः झटिति ऊर्ध्वं ज्वलति, झटिति ऊर्ध्वं ज्वलति, सः तस्य स्वभावः। एवं स्वभावः इति कल्पयितुं शक्यते कदा उत्पत्त्यनन्तरं द्वितीयक्षणे एव सः स्वभावः तेन प्रदर्श्यते चेत् ज्ञायते खलु। तस्य पदार्थस्य सः स्वभावः किमर्थं मध्ये नियामकः अपेक्षते इति प्रष्टुं शक्यते। अयं तर्कस्तु तदा सम्भवति यदि उत्पत्त्यनन्तरं द्वितीयक्षणे एव तस्य स्वभावं सः प्रदर्शयेत्, तदा एव स्वभावः इति वक्तुं शक्यते। इदानीं तु चिरकालं सुप्तं तिष्ठति इदम् अपूर्वम् उत्पन्नमपि कदाचित् फलं जनयति, तर्हि कदा इत्यत्र नियमनम् अपेक्षते, नियामकः अपेक्षते। यदा कदापि इत्युक्ते अव्यवस्था भविष्यति। अतः व्यवस्थया यदा कदाचित् व्यवस्थितकालदेशनिमित्तान्यपेक्ष्य फलदातृत्वं वक्तव्यं। तत्रापि बहु द्रष्टव्यं वर्तते। किञ्चित् अपूर्वम् उत्पन्नमिति कृत्वा अवश्यं फलं यदा अस्माभिः अपेक्षते तदा भवति इति नास्ति नियमः। प्रबलेन अपूर्वेण प्रतिबन्धो वर्तते वा इति द्रष्टव्यं। प्रबलेन अपूर्वेण प्रतिबन्धे कृते न भवति इत्यादिकं सर्वम् आलोच्य अपूर्वेण फलं दातव्यं चेत् कः आलोचयिता वर्तते तत्र? कश्चित् चेतनः अपेक्षते। स तु चेतनः जीवस्तु न भवति, तस्य असर्वज्ञत्वात् स्वकीयकर्मफल अपरिज्ञातृत्वाच्च। तस्मात् कर्मफलज्ञाता कश्चन चेतनः अवश्यम् अङ्गीकर्तव्यः इत्येव ईश्वरः अनेन प्रमाणेन सिद्ध्यति। एवञ्च सिद्ध्यन् ईश्वरः धर्मिग्राहकमानेनैव फलव्यवस्थापकत्वेनैव सिद्ध्यति इति सर्वैरपि वक्तव्यम् इति। ईश्वर एव मास्तु इत्युच्यते चेत् इयं व्यवस्था न भवति इत्यपि। अपूर्वमात्रेण व्यवस्था न भवति। ईश्वरः सिद्ध्यन् तथा सिद्ध्यतु, परन्तु ईश्वर एव न सिद्ध्यतु इत्युच्यते चेत् तत्र अपूर्वस्य नियमेन नियतफलदातृत्वं न शक्येत। इत्युक्ते फलं नियतं भवेत्, देशकालादिकं तु व्यवस्थितं न भवति। व्यवस्थितं नाम अस्माभिः चिन्तयितुं शक्या काचन व्यवस्था नास्ति। कदा किं भवति इति तु असर्वज्ञेन आलोचयितुं न शक्यते। इत्यवस्थायां सर्वज्ञे एव तद् आलोचकः कश्चन अपेक्षते इति तस्यैव फलदातृत्वं वक्तव्यम्। तदस्तित्वे च प्रमाणाभावात् अपूर्वस्य सत्त्वे प्रमाणमपि नास्ति। अन्यथानुपपत्तिप्रमाणम् अर्थापत्तिप्रमाणमिति चेत् अर्थापत्तिप्रमाणमिति चेत् न ईश्वरसिद्धेरर्थापत्तिक्षयात्। ईश्वरस्तु श्रुतः, इदं तु श्रुतार्थापत्या कल्पनीयं। तर्हि श्रुतेनैव ईश्वरेण उपपत्तौ श्रुतार्थापत्तिः क्षीणा भवति। ज्ञायते खलु? श्रुतार्थापत्तिः क्षीणा। श्रुतेनैव ईश्वरेण उपपत्तौ श्रुतार्थापत्तेः क्षयात् अपूर्वकल्पनम् अनावश्यकम्। ईश्वर एव कर्मफलदाता भवितुमर्हति इति मुख्यः पक्षः। उपपत्तेः इत्यनेन इदमेव। उपपत्तेः या उपपत्तिः भवता उच्यते तया एव उपपत्त्या नाम श्रुतार्थापत्या श्रुतार्थापत्या ईश्वरसिद्धा इति न। श्रुत्यन्तरस्य ईश्वरस्तु श्रुत्या सिद्धः। ईश्वरस्य फलदातृत्वं श्रुतार्थापत्या सिद्धं भवति। एवम् अपेक्षते च तत् इति। इत्युक्ते श्रुतार्थापत्या इदानीम् अपूर्वं सिद्ध्यतु वा, ईश्वरस्य कर्मफलदातृत्वं सिद्ध्यतु वा, अपूर्वस्य कर्मफलदातृत्वं सिद्ध्यतु वा ईश्वरस्य वा इति पृष्टे अनेकथा अस्माभिः वक्तुं शक्यते।
अपूर्वकल्पनापक्षे धर्मी कल्पनीयः धर्मश्च कल्पनीयः अपूर्वमिति किञ्चित् कल्पनीयं तस्य कर्मफलदातृत्वं च कल्पनीयं तदा पूर्वपक्षी वदेत् तथा न अपूर्वं तु श्रुतार्थापत्या सिद्ध्यति यागस्य स्वर्गसाधनत्वान्यथानुपपत्या अपूर्वं सिद्ध्यति तर्हि धर्मिग्राहकमानेन अपूर्वं सिद्ध्यत कर्मफलनियामकत्वेनैव सिद्ध्यति इति एवम् उच्यते चेदपि पदार्थद्वयं तु नूतनम् अङ्गीकृतम् अपूर्वं तस्य कर्मफलनियामकत्वं च द्वयं श्रुतार्थापत्या इति वक्तव्यम् अत्र तु ईश्वरविषये को लाभः इत्युक्ते ईश्वरविषये श्रुतिरस्ति ईश्वरस्तु न श्रुतार्थापत्या कल्पनीयः श्रुतार्थापत्तिर्नास्ति इति न ईश्वरविषये परन्तु श्रुतिरेव अस्ति किल ईश्वरस्तु श्रुतिसिद्धः श्रुत्या सिद्ध्यन् ईश्वरः कर्मफलदाता इति कल्पनीयं तावदेव कर्मफलदातृत्वमपि वस्तुगत्या श्रुतिसिद्धं तस्य सर्वं श्रुतिसिद्धम् इति वक्तुं शक्यते एवञ्च श्रुतिसिद्धेन ईश्वरेण उपपत्तौ अदृष्टस्य कल्पना मा अभूत् इति एकम् अपरञ्च अपूर्वकल्पनामात्रेण न सम्भवति इत्यपि उक्तं तस्य अचेतनत्वात् कालान्तरदेशान्तरभावी फलं नियमयितुं न शक्यते व्यवस्थया प्रापयितुं सः तद् न प्रभवति इति इदं तस्मात् अवश्यं चेतनेन भवितव्यम् इति स्थिते स एव भवतु कर्मफलव्यवस्थापकः किम् अपूर्वेण इति अपूर्वनिराकरणं वस्तुगत्या इदमपि ज्ञातव्यं नित्यकर्मणां यथाशक्तिन्यायेन अनुष्ठानम् इत्यादिकं यदि व्यवस्थापनीयं तर्हि ईश्वरः अपेक्षते ईश्वर अङ्गीकारं विना चेतनस्य फलदातृत्वं यदि नोच्येत तर्हि नित्येषु यथाशक्तिन्यायः इत्यादि न्यायः उपपादयितुं न शक्यते किमर्थम् कुतः इत्युक्ते अनेन यथाशक्ति कृतं वा इति कः विवेचकः वर्तते अनेन यथाशक्ति एव अनुष्ठितं वा न वा अपूर्वं तु किमपि न जानाति अपूर्वं किं पश्यति मम उत्पत्त्यर्थम् अङ्गानि सर्वाणि सन्ति वा न सन्ति तर्हि नोत्पत्तव्यं तावदेव अचेतनानाम् एवमेव खलु विवेचनं नास्ति कारुण्यादिकं न भवति तस्य अयं किमर्थं त्यक्तवान् तस्य स्थितिः कीदृशी किमर्थं तत् कर्म तेन न अनुष्ठितं तस्य जीवने कः प्रतिबन्धो जातः कस्याम् अवस्थायां सः वर्तते इत्यादिकम् अपूर्वं न पश्यति कृतं वा न वा न कृतं जातं प्रत्यवाय एव इत्येतदपेक्षया किमपि अपूर्वस्य पक्षतः आलोचयितुं न शक्यते कश्चित् अत एव नियामकः कश्चन सर्वत्रापि नियामकः कारुण्यादिमान् चेतनः कल्प्यते सर्वत्र यतः नियममात्रेण सर्वम् उपपद्यते इति नास्ति नियमस्य प्रवर्तकः कश्चित् चेतनः अपेक्षते नियमास्तु संसारव्यवस्थायां ये नियमाः इदानीं लौकिकाः अपि नियमाः अनेके क्रियन्ते खलु लोके अनेके नियमाः लौकिकाः क्रियन्ते एका संस्था वर्तते तस्याः संस्थायाः परिपालनार्थं केचन नियमाः अपेक्षन्ते अदृष्टार्थनियमाः न दृष्टार्थनियमाः एते नियमाः किञ्चित् कम्प्यूटर् यन्त्रद्वारा प्रवर्त्यन्ते चेत् कथं भवति अनेन कृतं वा न कृतं तर्हि तस्य नास्ति एवमेव सः कल्पयेत् तत् स्थाने कश्चित् चेतनः किमर्थं स्थापितः अयं लोकन्यायः इति वदामि ईश्वरकल्पनया अयं लोकन्यायः कश्चित् स्वामी नियामकः चेतनः कल्प्यते चेतनद्वारा एव अचेतनस्यापि नियामकत्वं कल्पनीयं न तु अचेतनद्वारा चेतनस्य अचेतनं यन्त्रं किमपि स्थापितम् अनेन एवं कृतं किं तस्य कर्तव्यं तत्र यथा नियमवाक्यं तत्र स्थापितं वर्तते तद्वत् इदं कर्तव्यम् इति सः वदति तथा आरब्धं चेत् अग्रे गन्तुं शक्यते वा न शक्यते तस्मात् चेतनस्य तत्र किं कार्यं वर्तते सः नीतिं पश्यति इत्युक्ते तत्र कीदृशः कथं वर्तते तस्य स्थितिः कीदृशी आसीत् सः कुतः तथा कृतवान् इत्येतत् सर्वं दृष्ट्वा तस्य पूर्वचरित्रं किमस्ति सः सज्जनो वा दुर्जनो वा एतत् सर्वम् आलोच्य सः किञ्चित् एवं भवतु इति तस्य विषये निर्णयं करोति दुष्टं वा अन्यथा यन्त्रं सिनेमा भवति तदेव भवति मया तदेव उक्तं यन्त्रद्वारा नियमिता काचन संस्था तिष्ठति वा न तिष्ठति तत्र चेतनस्य तर्हि कः उपयोगः इत्युक्ते चेतनस्तु
हार्दं द्रष्टुं शक्नोति, हार्दं द्रष्टुं शक्नोति। एतद् अपेक्षते। जगद्व्यवस्थापि अन्यथा न सम्भवति इति। जगद्व्यवस्था अन्यथा न सम्भवति, नियममात्रेण न सम्भवति। सर्वस्य नियमस्य परिपालनं नैव शक्यते। नियमास्तु किं किञ्चिदिव अन्तरङ्गं न भवति, बहिरङ्गमेव। नियमाः अपेक्षन्ते। इदमेव अदृष्टार्थनियमेष्वपि इयमेव स्थितिः इति वदामि। दृष्टार्थनियमेषु यो न्यायः स एव अदृष्टार्थेष्वपि नियमेषु, शास्त्रीयेषु नियमेष्वपि तथैव नियमो वर्तते। झटिति तथैव इत्युक्ते पुण्यं पापम् इति पुण्यपापयोर्व्यवस्थापि यदि अचेतनद्वारा कृता स्यात् तर्हि जगद्व्यवस्था नैव भवति, जगदुन्मथ्येत इत्येव। यथा लोके दृष्टार्थनियमानां विषये चेतनस्तु कारुण्यादिमान् यदि कश्चित् न स्यात् तर्हि तेन कस्य कीदृशी स्थितिः इति अज्ञात्वा एव यत्किञ्चित् यथा वाक्यं यदि प्रवर्त्येत नैव प्रवर्तयितुं शक्यते इति लोके दृष्टं। परन्तु आचार्यः एवम् उच्यमाने पुनः नैर्घृण्यादयः आगच्छन्ति चेत् आगच्छन्ति खलु ईश्वरे। न अयं पक्षपातो न इति उच्यते मया। न अयं पक्षपातः, अयं पक्षपातो न। कर्म दृष्ट्वैव इत्युक्ते कीदृशं कर्म किम् अनुष्ठितम् इत्येतावन्मात्रं न पश्यति सः ईश्वरः। कया भावनया अनुष्ठितम् इति पश्यति। एतत् सर्वम् अपेक्षते खलु। कर्मणः स्वरूपमात्रं फलजनकं वा, कया भावनया कृतं, कीदृशे सन्दर्भे कृतं। धर्माधर्मव्यवस्था तथा सामान्या वा। वाक्यं दृष्ट्वा वाक्यं ततः शाब्दबोधः झटिति अनुष्ठानम् एवं नास्ति, एवं नैव सम्भवति। अनुष्ठितं वा न अनुष्ठितम् एवं जातम्, एवं न। तत्र कया भावनया कृतं। कर्मणः स्वरूपमात्रं न अदृष्टजनकम्। एकमेव कर्म कदाचित् धर्मो भवति, कदाचित् अधर्मो भवति। एकस्मिन् सन्दर्भे क्रियमाणं धर्मो भवति, तदेव कर्म। धार्मिकं धर्मशास्त्रेण विहितमेव कर्म कदाचित् तन्न धार्मिकत्वेन न स्वीकर्तुं शक्यते इति भवति। तर्हि एतत् सर्वं किं भवति, नियमयितुं केन कीदृशे सन्दर्भे किं कया भावनया कृतम् इत्येतत् सर्वं परीक्षैव फलं यदि दातुं शक्नोति तर्हि सा व्यवस्था समीचीना भवति। तस्मात् तत्र चेतनस्य किञ्चित् व्यापारः अपेक्षते। चेतनस्तु तत्र नियमनं कुर्यात्। चेतनद्वारा तस्य चेतनस्य नियमनार्थं या व्यवस्था काचन व्यवस्था अपेक्षते खलु, तदर्थं शास्त्रं, धर्मशास्त्रं। यां कामपि व्यवस्थाम् अनादाय चेतनः नियमयति इत्युक्ते तदानीं पक्षपातित्वं स्यात्। तर्हि तदुपकारकत्वेन इमानि वाक्यानि वर्तन्ते। अस्माकमपि तथैव धर्मशास्त्रवाक्यानि व्यवहारे उपयोगीनि इत्येव। शाब्दबोधो जातः इति कृत्वा सर्वं तथैव क्रियते इति नास्ति, न शक्यते कर्तुम् इत्यपि वर्तते। तस्मात् तत्र शाब्दबोधयोस्तु व्यर्थः इत्यपि न, तात्पर्यं निर्णेतव्यं। तात्पर्यं निश्चित्यापि नीतिशास्त्रम् इति किञ्चित् अस्ति, तस्यापि बलं तस्यापि तत्र उपयोगं स्वीकृत्यैव धर्मव्यवस्था भवति लोके। एतादृशी एव धर्मव्यवस्था कर्तव्या इति यदा स्थितं तर्हि तस्य नियामकोऽपि तादृशः अपेक्षते। अतः अचेतनेन अदृष्टमात्रेण सर्वं निर्वोढुं न शक्यते। तस्मात् चेतनस्य तत्र उपयोगः कर्तव्यः एव। स तु प्रीतिकोपादिमान् इत्यपि कल्पयितुं शक्यते। यद्यपि प्रीतिर्नाम लौकिकी प्रीतिर्न, प्रीतिकोपादिकम् ईश्वरे कल्प्यतां। पुराणादिषु पठ्यते खलु ईश्वरस्य कोपो जातः, ईश्वरकोपः, ईश्वरप्रीतिः इति व्यवहारो वर्तते। ईश्वरप्रीत्यर्थमेव मया इदं क्रियते इति सङ्कल्पेन कर्मानुष्ठानं वर्तते, शिष्टाचारे वर्तते। यद्येवं क्रियेत तर्हि ईश्वरः कुप्यति इति आस्तिकानां व्यवहारो वर्तते। कल्प्यतां, प्रीतिकोपादिकं कल्प्यतां, तर्हि पक्षपातित्वम् आयाति वा तस्य इत्युक्ते न आयाति। लोके राजा सज्जनेषु प्रीतः सम्मानं करोति, सज्जनान् साधून् सम्मानयति, दुष्टान् नाशयति इति भवतु। इदानीं साधूनां सम्माननं करोति, प्रीत्या करोति वा न वा? प्रीत्या करोति। एतावता तस्य वैषम्यम् आगतं वा? राज्ञः वैषम्यम् आगतं वा? प्रीतिरस्ति इत्येतावता वैषम्यम् आगतं वा? कर्म दृष्ट्वा खलु प्रीतः सः।
साधूनां कर्म साधु शास्त्रानुसारी कर्म दृष्ट्वा सः प्रीतः प्रीतः सन् फलं ददाति दुष्टानां कर्म दृष्ट्वा कुपितः कुपितः सन् तान् नाशयति पक्षपातः आगतो वा न आगतः एवमेव अस्माकं दृष्ट्या ईश्वरेपि कल्पयितुं शक्यते इति ईश्वरस्तु मयि प्रीतः मदीयं साधुकर्म दृष्ट्वा मयि प्रीतः कर्मानुरूपं फलं कल्पयति मम असाधुकर्म दृष्ट्वा मयि कुपितः तत्र विपरीतं फलं यच्छति इत्येतस्यापि कल्पने न किमपि शास्त्रविरुद्धं किमपि न आपतति इति वाक्यानुसारी कल्पनं तत् एवञ्च ईश्वरस्य व्यावहारिक्याम् अवस्थायां प्रीतिकोपादिकमस्ति इति कल्पने कोऽपि वेदान्तविरोधो नास्ति वेदान्त आनुगुण्यमेव इति समर्थ्यते व्याख्यानेषु स्पष्टमेव लिखितम् इदं प्रीतिको तदनुसारेण प्रीतिकोपादिकल्पनेऽपि न कश्चित् विरोधः नित्यतृप्तत्वभङ्गो न भवति एतत् स्वस्य विषये नास्ति खलु परविषये सर्वम् ईश्वरस्तु प्रीतः इत्युक्ते कोऽर्थः स्वस्य उपकारकृतः इति कृत्वा एवम् एवम् एवं स्वस्य उपकारः इति किञ्चित् आलोच्य प्रीतः तदानीं लौकिकप्रभुतुल्यः भवति स्वस्य किमपि नापेक्षते परस्य सः शास्त्रानुसारेण करोति वा प्रीतः शास्त्रविरुद्धं करोति वा तस्मात् शास्त्रं प्रमाणं ते इति वर्तते इति तत्रापि तस्य योग्यतां दृष्ट्वा तदपि अपेक्षते मया पूर्वोक्तरीत्या अवगन्तव्यं शास्त्रं वर्तते कृतवान् वा न वा तावन्मात्रं न तस्य सः कर्तुं समर्थो वा न वा इदमपि पश्यति ईश्वरः कर्तुं समर्थो वा न वा तस्य स्थितिः कीदृशी वर्तते तस्यां कर्तुं शक्यायां स्थितौ अपि सः कृतवान् वा न वा तावदेव पश्यति इति एतत् सर्वं युक्तं कल्पयितुं शक्यम् ईश्वरस्य मध्ये व्यापारः अङ्गीक्रियते चेत् नो चेत् न शक्यते इत्येव श्रुतत्वाच्च न केवलम् उपपत्तेः एव ईश्वरं फलहेतुं कल्पयामः किं तर्हि श्रुतत्वादपि ईश्वरमेव फलहेतुं मन्यामहे एवं तथा हि श्रुतिर्भवति स वा एष महानज आत्मा अन्नादो वसुदानः इत्येवं जातीयका अन्नादः अन्नान् आदत्ते इति न आसमन्तात् ददाति इत्यर्थो वक्तव्यः यतः वसुदानः इत्यत्र वसुं ददाति इति वसुदानः तत् समभिव्याहारात् दः इत्युक्ते ददाति इति दः ददाति इति दः अन्नम् आददाति आददाति सम्यक् ददाति इत्यर्थः श्रुतिश्च वर्तते इति केवलम् उपपत्तिमात्रं न धर्मम् एवम् अत्र अपूर्वस्य अचेतनत्वम् इत्युक्तं खलु अचेतनस्यापि स्वभावतः इति वक्तुं शक्यते कुत्रचित् लोके अचेतनस्य अयं स्वभावः फलं ददाति इति तत्रैव मया इदानीं दोषः उक्तः अपूर्वस्तु स्वभावमात्रेण फलं ददाति इत्युक्ते स्वभावश्चेत् इदानीम् अव्यवहित उत्तरक्षणे सः प्रकटीभवेत् अव्यवहित उत्तरक्षणे व्यवहितकाले प्रकटीभवति इति कश्चित् स्वभावः यदा कल्प्यते कियत् व्यवधानम् इत्यत्र नियमः अपेक्षते कियत् व्यवधानमिति तदानीं तत्र व्यवस्थया व्यवधानमपि न सम्भवति प्रकृते कर्मफलविषये यत्र व्यवस्थया व्यवधानं नाम नियतरूपेण कल्पयितुं शक्यं व्यवधानं नास्ति अत्र कालव्यवधानम् एवमेव देशविशेषः नियतत्वं नाम अस्माभिः व्यवस्थया कल्पयितुं शक्यः कोऽपि नियमो नास्ति ज्योतिष्टोमः कृतो वा दशवर्षानन्तरम् एवं नियमो नास्ति शतवर्षानन्तरम् अस्य फलम् एवं नियमो वर्तते वा एवं विधा नियमः अपेक्षते तथा अस्ति वा नास्ति तथा नास्ति तस्मात् तत्र सर्वत्र तत्रापि यत् फल अचेतनं यत्किञ्चित् अस्ति सर्वस्य चेतननियन्त्रितत्वं वक्तव्यमित्येव अन्ततो गत्वा सिद्धान्तः चेतनेन अनियन्त्रितं किमपि अचेतनं न प्रवर्तते इत्येव स्वभावः इति वस्तुगत्या नास्त्येव स्वभावः इत्यपि कल्पयितुं शक्यते वा इति एका परीक्षा क्रियते मया शक्यते चेदपि नियतरूपेण यद् दृश्यते सः स्वभावः इति वक्तुं शक्यते इदं तु तद् नास्ति इति तदेव परस्परं प्रतिबद्धभावः वर्तते अस्ति बहु सङ्कीर्णं तत् कर्मफलव्यवस्थापनं नाम अत्यन्तसङ्कीर्णम् अनेकजन्मार्जितं
कर्म परीक्ष्य इदानीं किं फलदानाय किं प्रवर्तनीयम् इत्यत्र अतिसङ्कीर्णं तद् अतिसङ्कीर्णा प्रक्रिया तत्र वर्तते चेतननियमनं विना न शक्यते इति धर्मं जैमिनिरत एव धर्मं जैमिनि तत एव जैमिनिस्त्वाचार्यः धर्मं फलस्य दातारं मन्यते अत एव हेतोः श्रुतेरुपपत्तेश्च अत एव हेतोः श्रुतेरुपपत्तेश्च जैमिनि इदानीं पूर्वपक्षः क्रियते भोः जैमिनिरपि अपूर्वं कुतः अङ्गीकरोति श्रुतेः उपपत्तेश्च पूर्वं फलमतः उपपत्तेः श्रुतेश्च श्रुतत्वात् इत्युक्तं खलु जैमिनिरपि मीमांसकः श्रुतिम् उपपत्तिञ्च आलोच्यैव अपूर्वस्य फलदातृत्वं कल्पयति न तु निर्मूलम् इति इदानीं पूर्वपक्षः आरभ्यते श्रूयते तावदयमर्थः स्वर्गकामो यजेत इत्येवमादिषु वाक्येषु तत्र च विधिश्रुतेर्विषयाभावोपगमात् विषयभावोपगमात् यागस्वर्गस्य उत्पादकः इति गम्यते विधिश्रुतिः विधिश्रुतेर्विषयभावोपगमात् यागः स्वर्गस्य उत्पादकः इति गम्यते विधिश्रुतेर्विषयः यागः विधिश्रुतेर्विषयभावो नाम विषयत्वं विधिश्रुतेर्विषयत्वं वर्तते खलु यागे यागः खलु विधीयते इत्यर्थः यागो विधीयते चेत् विधिश्रुतिः विध्यर्थः इति टिप्पण्यां प्रवर्तना तस्य लिङ्गर्थस्य प्रेरणात्मनः यागः विषयः सत्यं तदेव विधिश्रुतेः श्रुतेर्विषयः इति वा श्रुतेरर्थस्य विषयः इति वा अर्थद्वारा श्रुतेर्विषयः इत्यपि सम्भवति एवं प्रवर्तनां बोधयति विधिः प्रवर्तनाविषयकः यागः यागे प्रवर्तिते इति प्रवर्तनाप्रयोज्यप्रवृत्तिविषयः इत्यर्थः प्रवर्तनाविषयो नाम प्रवर्तनाप्रयोज्य स्वप्रयोज्यप्रवृत्तिविषयतासम्बन्धेन प्रवर्तनाविषयः यागः तेन किं भवति स्वर्गस्य उत्पादक इति गम्यते इत्यस्य अर्थः कः इष्टसाधनत्वं विना प्रवृत्तिर्न सम्भवति इष्टसाधनताज्ञानं विना प्रवृत्तिर्न सम्भवति इति कृत्वा वस्तुतः इष्टसाधनत्वं तत्र वक्तव्यं यागे किं तदिष्टमित्याकाङ्क्षायाम् उपपदेन उपस्थापितः स्वर्ग एव कामनाविषयतया उपपदेन उपस्थापितः स्वर्ग एव भाव्यत्वेन अन्वेति इति कल्प्यते तर्हि इयं श्रुतिः किं बोधयति इत्युक्ते यागस्वर्गयोः कार्यकारणभावं बोधयति तेन ज्ञायते मध्ये अपूर्वं वर्तते इति मध्ये कश्चित् व्यापारः अपेक्षते इति ज्ञायते यतः अव्यवहितोत्तरक्षणे फलं जनयत्येव इति नियमो नास्ति करणस्य कानिचित् करणानि अव्यवहितोत्तरे उत्तरक्षणे फलं जनयन्ति कानिचित् करणानि तु व्यवहितमेव फलं जनयन्ति यदा व्यवहितमेव फलं जनयन्ति तदानीं तत्र मध्ये व्यापारः कल्प्यते यथा औषधं दीयते रोगनिवृत्त्यर्थम् औषधस्वीकार उत्तरक्षणे रोगो निवर्तते इति नास्ति कालान्तरे रोगो निवर्तते इत्यस्य अर्थः कः मध्ये औषधपानानन्तरं कश्चित् व्यापारो वर्तते इति समानन्यायेन अत्रापि कश्चित् व्यापारः कल्पयितुं शक्यते तत्र च विधिश्रुतेः विषयभावोपगमात् यागः स्वर्गस्य उत्पादकः इति गम्यते एवं स्वर्गस्य उत्पादकः इति गम्यते अन्यथा ह्यननुष्ठातृकः यागः आपद्येत तत्र अस्य उपदेशवैयर्थ्यं स्यात् यदि इष्टभाव्यकत्वं नास्ति अन्यथा इत्यस्य अर्थः इष्टभाव्यकत्वं यदि न स्यात् तर्हि अननुष्ठातृकः स्यात् कोऽपि तत्र नानुष्ठेत् इष्टं फलम् उपदेशवैयर्थ्यं स्यात् इष्टं किञ्चित् फलम् अवश्यम् अपेक्षते दोषः भवति चेदपि प्रवर्तते तत्रापि इष्टम् अपेक्षते एव दोषवारणमेव इष्टं तन्न जन्यमेव किञ्चित् इष्टं सर्वत्र कल्पयितुं शक्यते इत्येव सिद्धान्तः तथैव प्रवर्तते इति नियमः अस्ति वा सर्वत्र कल्पयितुं शक्यते भवतु अत्र तु नित्यविधिर्नास्ति अयं नित्यविधिस्थले अकरणे प्रत्यवायोपि कल्पयितुं न शक्यते न काम्यविधिस्थले अकरणे प्रत्यवायकल्पने प्रमाणं नास्ति ननु अनुक्षणविनाशिनः कर्मणः फलं न उपपद्यते इति परित्यक्तोऽयं पक्षः अयं पक्ष एव खलु अस्माभिरादौ परित्यक्तः अनुक्षणविनाशिनः सकाशात् फलं न भवति इति यद्यपि श्रुतिरस्ति स्वर्गकामो यजेत इति
परन्तु केवलं कर्मणः सकाशात् तत् फलं भवति इति कल्पयितुं न शक्यते तस्य अनुक्षणविनाशित्वात् नैष दोषः श्रुतिप्रामाण्यात् श्रुतिश्चेत् प्रमाणं यथा अयं कर्म अत्रापि अन्वक्षविनाशिनः इत्येव अत्रापि पाठः तत्र अन्वक्षविनाशी च अत्रापि तथैव श्रुतिप्रामाण्यात् श्रुतिश्चेत् प्रमाणं यथा अयं कर्मफलसम्बन्धः श्रुतः उपपद्यते तथा कल्पयितव्यः यथा अयं कर्मफलसम्बन्धः श्रुतः उपपद्यते श्रुतिप्रामाण्यात् तथैव कल्पयितव्यं न च अनुत्पाद्य किमप्यपूर्वं कर्म विनश्यत् कालान्तरितं फलं दातुं शक्नोति अनुत्पाद्य किमप्यपूर्वं पूर्वम् अविद्यमानं किमपि अनुत्पाद्य विनश्यत् कर्म कालान्तरितं फलं दातुं न शक्नोति अपूर्वशब्दस्य प्रवृत्तिनिमित्तं तदेव पूर्वम् अविद्यमानम् अपूर्वम् अतः कर्मणो वा सूक्ष्मा काचित् उत्तरावस्था फलस्य वा पूर्वावस्था अपूर्वं नाम अस्ति इति तर्क्यते अतः अपूर्वं नाम किञ्चित् अस्ति इति श्रुतार्थापत्य तर्कयितुं शक्यते कथं द्वेधा कर्मणो वा सूक्ष्मावस्था कर्मणो वा सूक्ष्मा काचित् उत्तरावस्था फलस्य वा पूर्वावस्था अपूर्वं नाम अस्ति इति तर्क्यते इति तत्र किं स्वीकर्तव्यम् इत्यतः किं विनिगमकं मास्तु यत्किमपि एकं स्वीकर्तव्यं द्वेधा तत्र कर्मनिष्ठा जनकता फलजनकतान्यथानुपपत्त्या यदि कल्प्यते तर्हि कर्मणः सूक्ष्मावस्था इति कल्पनं फलनिष्ठजन्यतानुपपत्त्या यदि कल्प्यते फलस्य पूर्वावस्था इति कल्पनं नाम तत्र विनिगमनाविरहस्य विषयो नास्ति यतः वस्तुद्वयं न इदम् एकमेव वस्तु कल्पकभेदेन द्वेधा कल्प्यते इति कल्प्यतावच्छेदकं कल्प्यतावच्छेदकं भिन्नं भवति तावदेव एकमेव वस्तु अपूर्वं नाम तर्हि वस्तुन्तरमित्येव आगतं न पश्यन्तु कर्मणः उत्तरावस्था त्वेन रूपेण यदा कल्प्यते तदानीम् अन्यपदार्थः फलस्य पूर्वावस्थात्वेन कल्प्यते चेत् अन्यपदार्थः इति न एक एव पदार्थः कर्मनिष्ठजनकतान्यथानुपपत्त्या कल्प्यते तर्हि कर्मणः उत्तरावस्थात्वेन कल्प्यते स एव पदार्थः फलनिष्ठजन्यतानुपपत्त्या यदा कल्प्यते तदा फलपूर्वावस्थात्वेन कल्प्यते एक एव पदार्थः तस्मिन् पदार्थे कर्मनिरूपित उत्तरावस्थात्वं च वर्तते फलनिरूपित पूर्वावस्थात्वं च वर्तते तावदेव तत्र विनिगमनाविरहस्य प्रसक्तिर्नास्ति कल्पकं द्वेधा प्रवर्तते इति तावदेव कल्पकं प्रमाणम् अर्थापत्तिः द्वेधा प्रवर्तते इत्येव पश्यन्तु एकं वदामि नैयायिकादिग्रन्थेषु मीमांसाग्रन्थेषु अपि दृश्यते अपूर्वकल्पनं मास्तु कर्मध्वंस एव व्यापारो भवतु इत्येकं कल्पनमस्ति किल कर्मध्वंसः एतस्य खण्डनमपि क्रियते वस्तुगत्या किं भवति कर्मध्वंसः एव व्यापारो भवतु इति कल्पनस्य किञ्चित् लाघवं तात्पर्यं स्वारस्यं ते किं वदन्ति कर्मध्वंसस्तु क्लुप्तः कर्मप्रतियोगिकध्वंसस्तु क्लुप्तः कर्मप्रतियोगिकध्वंसे व्यापारत्वं कल्पनीयम् इति कृत्वा किञ्चित् लाघवं वर्तते इति कर्मध्वंस एव व्यापारो अस्तु इत्येकं पक्षमुद्भाव्य तत् खण्डयन्ति ते फलानन्त्यं स्यात् इति फलानन्त्यं स्यात् ध्वंसस्य नित्यत्वात् फलानन्त्यं स्यात् पुनः प्रतिबन्धकाभावादिकं कल्पनीयम् इत्यादि गौरवं स्यात् अतः तद् मास्तु धर्म्यन्तरमेव कल्पयिष्यामः इत्येवं रूपेण ते अपूर्ववादं समर्थयन्ते मुक्तावल्यादौ अपि वर्तते अहमिदानीं किं वदामि वस्तुगत्या इदं कर्मध्वंसस्य व्यापारत्वकल्पनम् अत्यन्तम् अयुक्तम् इति भाति अस्माकं कर्म कारणं तस्य ध्वंसः व्यापारः इति अतीव असमञ्जसमिति भाति परन्तु पश्यन्तु सत्कार्यवादिनां पक्षकः फलं सूक्ष्मरूपेण तिष्ठति सत्कार्यवादस्य अङ्गीकारपक्षे ध्वंसो नाम कः को नाम ध्वंसः भावविकारः कश्चन ध्वंसो नाम वस्तुनः सूक्ष्मावस्था एव एवं खलु निरन्वयविनाशवादिनां पक्षे सः क्लेशः
सान्वयविनाशवादिनां पक्षे क्लेशः एवं तदेव परिष्कृतमिति वदामि। कर्मणः उत्तरावस्था इत्युक्ते इदानीं घटस्य मुद्गरपातेन नष्टस्य या उत्तरावस्था स एव घटध्वंसः। कारणतादात्म्येन अवस्थानम् इदमेव ध्वंसः इत्युच्यते। कारणतादात्म्यमात्रेण अवस्थानम्। एवञ्च इदमेव कर्मध्वंसः व्यापारः इति अयमेव पक्षः सत्कार्यवादिनां दृष्ट्या यदा परीक्ष्यते तदा कर्मणः उत्तरावस्था इत्येव आगतम्। अवगम्यते वा? इदमेव कल्पितमिति। परन्तु सूक्ष्मस्य वस्तुनः व्यापारत्वं कल्पयितुं शक्यते वा? कुतः न कल्पयितुं शक्यते? अन्यत् स्थूलं प्रति व्यापारत्वं कल्पयितुं शक्यते। तत्सर्वं सर्वं शक्यते। एवञ्च तदेव ध्वंसपक्ष एव किञ्चित् परिष्कृत्य स्वीकृतः। तस्य नैयायिकोक्तरीत्या नित्यत्वादिकं मास्तु। इतः परं तस्य पुनः परिणामो भविष्यति। एवं रीत्या स्वीकृत्य यदा कल्प्यते तर्हि कर्मध्वंसः इति यः शब्दः तद् नैयायिकपरिभाषां परित्यज्य साङ्ख्यपरिभाषां स्वीकृत्य यदा कल्प्यते तदेव इदम् आगतम् उत्तरावस्था इति। नाशो नाम स एव खलु सत्कार्यवाददृष्ट्या इति ज्ञातव्यम्। तथा च कर्मणो वा सूक्ष्मा काचित् उत्तरावस्था फलस्य वा पूर्वावस्था पूर्वं नाम अस्ति इति तर्क्यते। उपपद्यते च अयमर्थः उक्तेन प्रकारेण ईश्वरस्तु फलं उक्तेन प्रकारेण उपपद्यते च अयं पक्षः। एवञ्च श्रुतिः श्रुतिर्नाम श्रुतार्थापत्तिः। त्वयापि श्रुतार्थापत्तिरुक्ता श्रुतिरपि उक्ता परन्तु श्रुतार्थापत्तिरेव इदानीं श्रुतिरिति स्वीकर्तव्यम्। अत्र ईश्वरस्तु फलं ददाति इत्यनुपपन्नम् इदमेव वक्तव्यं। भवदीयपक्षस्तु अयुक्तः इति जैमिनिर्वदति। कुतः ईश्वरः फलं ददाति इति पक्षः तव अस्ति तदनुपपन्नं। कुतः अविचित्रस्य कारणस्य विचित्रकार्यानुत्पत्तेः वैषम्यनैर्घण्यप्रसङ्गात् अविचित्रस्य कारणस्य ईश्वरस्य ईश्वरस्तु एकरूपः स एव फलं ददाति इत्युक्ते किञ्चित् अनादाय फलं ददाति इति केनचित् कल्पयितुं शक्यते वा? कारणवैलक्षण्यम् अवश्यम् अपेक्षते। तर्हि केवलः ईश्वरः फलं ददाति इति तव पक्षश्चेत् सः अतीव असङ्गतो भवति। वैषम्यनैर्घृण्यञ्च प्रसज्येयाताम् तदनुष्ठानवैयर्थ्यापत्तिश्च भवति। कर्मानुष्ठानं व्यर्थं स्यात् कदाचित्। कुतः? कुपितः ईश्वरः तूष्णीमेव कुपितः एवमेव कुपितः फलं न ददाति इति स्यात्। ईश्वरस्य फलदातृत्वं यदि उच्यते तर्हि सः किञ्चित् कर्म अननुसृत्य फलं ददाति इत्युच्यमाने किं भवति? अपूर्वं पुण्यपापे अननुसृत्य ईश्वरः फलं ददाति इत्युक्ते कस्यचित् कर्मणः फलं न स्यात् कस्यचित् स्यात् अकृतस्यापि फलं स्यात् इत्येवं कृतः न अकृताभ्यागमादिकमेव स्यात्। वैषम्यनैर्घृण्यादिकं च ईश्वरस्य स्यात्। तस्मात् तस्मात् अवश्यम् अपूर्वं त्वयापि कल्पनीयं। पुण्यपापे अनुसृत्य ईश्वरः फलं ददाति इति कल्पनीयं चेत् अवश्यं पुण्यपापयोः अङ्गीकारः तवापि आवश्यकः इति। यतः फलदानकाले ईश्वरः किं द्रष्टुमर्हति? तस्य कीदृशम् अपूर्वं फलदानकाले तत्र किं तिष्ठति? पुण्यपापे एव खलु तिष्ठतः। पुण्यपापे तिष्ठतः तद्दृष्ट्वा कीदृशं फलं दातव्यम् इति ईश्वरेण निश्चेतव्यं। तेन तस्य वैषम्यनैर्घृण्यादिकं वारयितुं शक्यते। तस्मात् फलदानकाले स्थितियोग्यं किञ्चित् अवश्यं कल्पनीयमेव। तदेव अपूर्वं मया कल्प्यते। तर्हि अपूर्वमेव भवतु ईश्वरो मास्तु इति पुनः जैमिनेः शङ्का। जैमिनेः पक्षः अयमेव। यद्यपि तस्य एकम् उत्तरम् उक्तमेव परन्तु पूर्वपक्षस्तु पश्चात् उक्तः तावदेव। पूर्वं तु बादरायणो हेतुव्यपदेशात् बादरायणपक्षे तत्तु नेष्यते। बादरायणस्त्वाचार्यः पूर्वोक्तमेव ईश्वरं फलहेतुं मन्यते। केवलात् कर्मणः अपूर्वाद्वा केवलात् कर्मणः अपूर्वाद्वा केवलात् फलम् इत्ययं पक्षः तु शब्देन व्यावर्त्यते। केवलात् कर्मणः फलम् इति पक्षः व्यावर्त्यते। केवलात् अपूर्वाद् वा फलम् इत्यपि पक्षः व्यावर्त्यते। कर्मापेक्षाद् अपूर्वापेक्षाद् वा यथा तथा अस्तु ईश्वरात् फलम्। ईश्वरात् फलम् इति सिद्धान्तः।
तत्तु कर्मसापेक्षादिति वक्तव्यं कर्मजन्य अपूर्वसापेक्षादिति वा अस्तु अपूर्वमिति नापेक्षते नापेक्षते वस्तुगत्या वस्तुगत्या नापेक्षते कथं नापेक्षते इत्युक्ते वैषम्यनैर्घृण्ये परिहर्तव्ये एतदर्थं किम् अपेक्षते कर्मानुसारि फलदातृत्वं वक्तव्यं कर्म ईश्वरः जानाति मया कथं पूर्वमुक्तमासीत् फलोत्पत्तिकाले स्थितियोग्यं किञ्चित् अपेक्षते इति किमर्थम् अपेक्षते तदनुसारेण ईश्वरेण फलं दातव्यम् अस्तु तदनुसारेण इत्युक्ते कर्मानुसारेण इति पर्याप्तं खलु यदा कर्म सः कृतवान् तदा ईश्वरः जानाति एव सर्वज्ञत्वात् अनेन किं कर्म कृतमिति तदेव सः स्मृत्वा ददाति इति कल्पयितुं शक्यते इदानीं कर्मणः फलदानकाले किं तिष्ठति इति इत्येव ईश्वरेण द्रष्टव्यमित्यस्ति वा पूर्वं तेन किं कर्म कृतम् इति ईश्वरस्तु विस्मरति इति नास्ति सर्वज्ञत्वात् एवञ्च ईश्वरः यदा अनेन कर्म कृतं तदानीं किं कृतं कथं कृतम् इति सम्यक् जानाति तदनुसारेण कालान्तरे फलं ददाति इत्येतावन्मात्रेण कल्पनं सम्भवति वैषम्यनिर्घृण्योरपि परिहारो भवति इति स्थिते मध्ये अपूर्वं न कल्पनीयम् परन्तु तत्र कश्चन व्यापारवत्वं विना फलाव्यवहितपूर्वक्षणवृत्ति व्यापारवत्वं विना यागस्य स्वर्गकारणत्वं नोपपद्यते तदर्थं कश्चित् व्यापारः कल्पनीयः कः व्यापारः ईश्वरस्य प्रीतिकोपावेव व्यापारौ तर्हि प्रीतिः तावत्पर्यन्तं तिष्ठति इति वक्तव्यं तिष्ठतु अपूर्वसमानः एव कश्चित् पदार्थः आगतः इति अपूर्वसमानः एव कश्चित् पदार्थः आगतः इत्युक्ते सत्यं परन्तु सः श्रुतः खलु तस्मात् स्वीक्रियते इत्युक्ते ईश्वरस्य फलदातृत्वकल्पनमात्रेण कृतः न कृताभ्यागमः वारयितुं शक्यते अनुष्ठानवैयर्थ्यं वैषम्यनैर्घृण्यं सर्वं वारयितुं शक्यते इदं न वारयितुं शक्यते कारणत्वम् अत एव भाष्यकारैः अपूर्वं न त्यक्तं कर्मणः सकाशात् अपूर्वाद्वा अपूर्वमपि स्वीकृतं पुण्यपापयोरपि स्वीकारः कृतः तत्र इदमपि कारणं वस्तुगत्या पुण्यपापयोरपि साक्षात् श्रुतिप्रतिपादितुम् अस्ति एव केवलं श्रुतार्थापत्या कल्पनमिति न पुण्यपापे अपि श्रुत्या प्रतिपादिते एव किल धर्मक्षरति कीर्तनादित्यत्र पुण्यपापे आदाय एव योजनं कर्तव्यं कीर्तनात् क्षरणयोग्यत्वं कर्मणस्तु न कर्मजन्यस्य अन्यस्य कस्यचित् वक्तव्यं यदा कर्म तु पूर्वमेव क्षीणं कीर्तनात् क्षीयते इति किम् इदं कीर्तनात् क्षीयमाणं किं तत् इत्युक्ते कर्म तु न कर्म तु तदा एव नष्टं कर्मजन्यम् अन्यत् किञ्चित् नश्यति इत्यर्थः इयं युक्तिः ज्ञायते खलु कीर्तनात् नश्यति इत्युक्तं मया घोषणं कृतम् एवमेव पुण्यं कृतम् इति उच्यते चेत् नश्यति इति किं नश्यति न तावत् कर्म नश्यति इति वक्तुं शक्यं कर्मणः प्रागेव नष्टत्वात् नापि फलं नश्यति इति वक्तुं शक्यं फलस्य एतावत्पर्यन्तम् अनारब्धत्वात् अतः मध्ये विद्यमानं किञ्चित् नश्यति इति वक्तव्यम् इदानीम् ईश्वरवादिना किं वक्तव्यम् ईश्वरप्रीतिर्नश्यति इति मया तु अपूर्वं नश्यति इति वक्तव्यं तर्हि किमपि मध्ये उत्पन्नं तस्य अपूर्वमिति संज्ञा क्रियतां पुण्यमिति संज्ञा क्रियताम् ईश्वरप्रीतिः इति संज्ञा क्रियतां कापि संज्ञा क्रियताम् इत्येव आगतम् एवञ्च संज्ञायामेव वैमत्यम् इति आगतं खलु तस्मात् भाष्यकारैः अपूर्वापेक्षाद्वा इत्युक्तं तस्य अपूर्वमिति संज्ञा भवताम् इष्टा वा भवतु न वा तावदेव मध्ये कश्चित् व्यापारः अपेक्षते इत्यस्याम् अवस्थायाम् अपूर्वम् अङ्गीक्रियते अपूर्वस्थाने ईश्वरप्रीतिः इति वा स्वीक्रियताम् किञ्चित् अङ्गीकर्तव्यमेव इति यथा तथा वा अस्तु ईश्वरात् फलम् ईश्वरनियमनं विना तद्भवति इति एतत् अस्माभिः नाङ्गीक्रियते इति सिद्धान्तः कुतः हेतुव्यपदेशात् धर्माधर्मयोरपि कारयितृत्वेन ईश्वरः हेतुः व्यपदिश्यते फलस्य च दातृत्वेन एष ह्येव साधुकर्म कारयति यं तं कारयति तं यमेभ्यो लोकेभ्यः उन्निनीशते इदं ज्ञायते खलु अत्र यदि अत्र कारयति इति श्रुतौ स्वीकृतं तद् व्यर्थं स्यात् यदि ईश्वरस्य फलदातृत्वं कर्मापेक्षां विना यदि भवेत् तर्हि कारयित्वा ददाति इति व्यर्थम् अतः कर्मापेक्षा एव ईश्वरः ददाति इति तत्रापि कर्मापेक्षः इत्येव उक्तं मध्ये अन्यापेक्षा इति नोक्तं तस्मात् कर्मानुसारि फलदातृत्वम् इत्येव इदानीं सिद्धान्तः मध्ये व्यापारत्वम् अपेक्षते कल्पनीयम् अन्यथा
नाम फलाव्यवहितपूर्वक्षणवृत्ति व्यापारवत्वं विना कस्यापि करणत्वं अपेक्षितं मध्ये अपेक्षितं यत्किमपि कल्प्यतां परन्तु श्रुतं परित्यज्य कल्पयितुं युक्तं वा न युक्तं खलु तावदेव तस्मात् ईश्वरस्य फलदातृत्वम् इति श्रुतौ स्पष्टमुक्तं तस्य दातृत्वस्य उपपादनाय यत्किञ्चित् मध्ये कल्पनीयं तत् कल्प्यतां न विरोधः परन्तु दातृत्वं साक्षात् श्रुतं तत् परित्यज्य कल्पयितुं न युक्तम् तावदेव इदानीं जैमिनिः शिक्षणीयः तावदेव अन्यत् सर्वं जैमिन्युक्तमपि सम्मतमेव एष एव असाधुकर्मकारयति तं यमधो निनीशते इत्यादि इति स्मर्यते च अयमर्थः भगवद्गीतासु यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहं स तया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् मयैव विहितान् हि तान् इदं ज्ञायते प्रेरितान् यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति यस्य भक्तस्य यस्मिन् स्वरूपे विहिते शास्त्रेषु ईश्वरस्य उपासनार्थानि अनेकानि रूपाणि विहितानि वर्तन्ते तस्मिन् तेषु मध्ये यस्मिन् रूपे यस्य भक्तस्य आदरो दृश्यते सः तद् अर्चनं कर्तुम् अर्हति तस्य अचलां श्रद्धां तामेव विदधाम्यहम् अहमेव तां श्रद्धां तस्मिन् विदधामि तया श्रद्धया सह यादृशम् आराधनं करोति तदनुसारेण फलम् अहं प्रयच्छामि स्पष्टं वदति सर्ववेदान्तेषु च ईश्वरहेतुका एव सृष्टयः व्यपदिश्यन्ते तदेव च ईश्वरस्य फलहेतुत्वं यत् स्वकर्मानुरूपाः प्रजाः सृजति इति इदमेव फलहेतुत्वं तदीयकर्मानुसारेण ताः सृजति इदमेव सृजति इत्युक्ते तदीयं शरीरं प्रयच्छति इत्यर्थः कार्यानुपपत्यादयोऽपि दोषाः कृतप्रयत्नापेक्षत्वात् ईश्वरस्य न प्रसज्यन्ते परायत्ताधिकरणे उक्तं वैषम्यनिर्घृण्याधिकरणे उक्तं तर्हि अनुपपत्यादयो कृतप्रयत्नसापेक्षत्वात् कृतप्रयत्नापेक्षस्तु इति सूत्रं तत्र विहितप्रतिषिद्धा वैयर्थ्यादिभ्यः इति सूत्रं प्रयत्नापेक्षस्तु विहितप्रतिषेधः वैयर्थ्यादिभ्यः एवम् इति श्रीमत्परमहंसपरिव्राजकाचार्य श्रीगोविन्दभगवत्पूज्यपादशिष्य श्रीमच्छङ्करभगवतः कृतौ श्रीमच्छारीरकमीमांसा भाष्ये तृतीयाध्यायस्य तृतीयः पादः द्वितीयः पादः